नमः। सर्वेभ्यः स्वागतम्। सरस्वती वंदनया प्रारंभं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। शारदा शारदाम्भोज वदनां वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रिया। श्रियकान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। तर्हि वयं गतकक्षायां किं किं पठितवन्तः वदामः। बुधवासरस्य कक्षायां वयं किं किं पठितवन्तः? समीर जी संख्यां पठितवन्तः। पश्यतु एकवारं पश्यामः किं किं पठितवन्तः। क्रियापदानि पठितवन्तः, षष्ठी विभक्तिं पठितवन्तः, इतः आरम्भं कृतवन्तः। सः तस्य शीघ्रं शीघ्रं पठामः। किं किं पठितवन्तः वाक्यानि पठामः एकवारं पुनः स्मरणार्थम्। हाँ, समीर महोदय प्रारम्भं करोतु। जी पठतु। अत्र प्रथमं स्लाइड् सम्पूर्णं पठतु। तस्य पिता शिवः। कस्य पिता शिवः? गणेशः पिता शिवः। तस्य माता पार्वती। कस्य माता पार्वती? तस्य माता पार्वती। तस्य अग्रजः कार्तिकेयः। कस्य अग्रजः कार्तिकेयः? तस्य अग्रजः कार्तिकेयः। उत्तमम्। अमूल्या जी भवती पठतु अग्रे। तस्य पितः मुकेशः। कस्य पितः मुकेशः? पिता नास्ति महोदय, पतिः अस्ति। पतिः, तस्याः पतिः। पति मुकेशः। तस्य पुत्री अन्यः। तस्याः पुत्री अनया। अनया। कस्य पुत्री अनयः? तस्य पुत्रः अध्यात्मः। कस्य पुत्रः अध्यात्मः। भवती कक्षा समाप्ति अनन्तरं पुनः अभ्यासं न कृतवती, सत्यं खलु? अतः अभ्यासः करोतु। यदा कक्षा पूर्णा भवति अनन्तरं पुनः चिन्तनं करणीयम्, अभ्यासः करणीयः। अहं किं पठितवती कक्षायाम्, आचार्यः किं किं पाठितवान्, अहं कुत्र कुत्र दोषं कृतवती, कुत्र कुत्र परिष्कारः करणीयः, एवं किञ्चित् अभ्यासः आवश्यकः भवति। अस्तु अस्तु। अग्रे अग्रे दिव्यांशी वदति।
दिव्यांशी जी। वदतु अग्रे। रामस्य पिता दशरथः। पिता नहीं, रामस्य पिता, पिता नहीं, विसर्गः नास्ति। रामस्य पिता दशरथः। दशरथ। अग्रे। कृष्णस्य पिता वसुदेवः। हम्म गणेशस्य पिता शिवः। हम्म लवस्य पिता रामः। हम्म अर्जुनस्य पिता पाण्डुराजः। उत्तमम्। मेघनाथस्य पिता रावणः। शोभनम्। हाँ, समीर जी वदतु अग्रे। रामस्य पुत्रः नहीं, दशरथस्य पुत्रः रामः, वसुदेवः पुत्रः कृष्णः, शिवः वसुदेवस्य। वसुदेवस्य पुत्रः कृष्णः, शिवस्य पुत्रः गणेशः, रामस्य पुत्रः लवः, पाण्डुराजः राजस्य पुत्रः अर्जुनः, रावणस्य पुत्रः मेघनादः। उत्तमम् जी, वदतु अग्रे। पञ्चतन्त्रस्य लेखकः विष्णुशर्मा, हम्म। गोदानामस्य लेखकः गोदानं, गोदानस्य। गोदानस्य लेखकः प्रेमचन्दः, महाभाष्यस्य लेखकः पतञ्जलिः, महाभारतस्य पतञ्जलिः, पतञ्जलिः। महाभाष्यस्य लेखकः पतञ्जलिः, महाभारतस्य लेखकः व्यासः, रामायणस्य लेखकः वाल्मीकिः, मेघदूतस्य लेखकः कालिदासः। उत्तमम्। अमूल्ये भवती वदतु। उमा उमः पति शिवः। हरि ओम्। उपरि पश्यतु, सर्वतो उपरि एका पंक्ति लिखिता अस्ति, एकं वाक्यम् अस्ति तत्र, तत् पठतु प्रथमम्। सीत सीत नहीं नहीं, सीता नहीं, हरि ओम्। उपरि जानाति खलु, उपरि। फर्स्ट अत्र पश्यतु, एरो दृश्यते अत्र, अत्र एका पंक्ति लिखिता अस्ति, एकं वाक्यम्, एतद् वाक्यं पठतु। एतद् वाक्यम्। उमः सीतः सुभद्रः कौसल्यः अहल्यः तथा नास्ति, सत्यभामः। तथा नास्ति। उमायाः पतिः शिवः। उमायाः पति शिवः। सीतयः पति रामः। सुभद्रः पतिः अर्जुनः। कौसल्यः पतिः दशरथः। अहल्यः पतिः गौतमः। सत्यभामा पतिः कृष्णः। हाँ, मध्ये एका दूरवाणी आगता आसीत्, अतः समस्या अभवत्। एकक्षणम्।
उमा उमायाः अमूल्या जी अधुना पठतु। मायाः पतिः शिवः, सीता पतिः रामः, सुभद्रायाः पतिः अर्जुनः, पतिः कौसल्यायाः पतिः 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 हम्म, दशरथः, अहल्यायाः पतिः गौतमः, सत्यभामायाः पतिः कृष्णः। भवती किम् उक्तवती जानाति? कौसल्यायाः पतिः गौतमः उक्तवती। कौसल्यायाः पतिः गौतमः नास्ति, अहल्यायाः पतिः अस्ति गौतमः, कौसल्यायाः पतिः दशरथः अस्ति। ऐसे आप किसी को भी किसी का पति बना दोगे तो किम भविष्यति जानाति? अस्तु अग्रे। शिवस्य पत्नी उमा। शिवस्य पतिः उमा, पति नहीं है, शिवस्य पति उमा अस्ति क्या? शिव जी के पति है क्या उमा? पत्नी अस्ति, पत्नी न तो पति। उमायाः पतिः शिवः, शिवस्य पत्नी उमा। रामस्य पत्नी सीताः, सीता, ओनली सीता, सीताः नास्ति, सीता। सीता अर्जुनस्य पत्नी सुभद्रा, दशरथस्य पत्नी कौसल्या, गौतमस्य पत्नी अहल्या, कृष्णस्य पत्नी सत्यभामा। सत्यभामा, उत्तमम्। दिव्यांश वदतु। दिव्यांशी। माद्र्याः पुत्रः नकुलः। अग्रे। कुन्त्याः पुत्रः अर्जुनः। पार्वत्याः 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 पुत्रः नकुलः। पार्वत्याः पुत्रः गणेशः। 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 कैकेय्याः पुत्रः भरतः। गान्धार्याः पुत्रः दुर्योधनः। मन्दोदर्याः पुत्रः मेघनादः। शोभना। समीर जी, क्रियापदानि वदतु। समर्थः किं करोति? समर्थः गच्छति, समर्थः आगच्छति। अर्णवः किं करोति? अर्णवः पश्यति। समर्थः किं करोति? समर्थः उपविशति। समर्थः उपविशति न उपविशति। समर्थः किं करोति? समर्थः उपविशति। समर्थः उत्तिष्ठति। शोभना। अमूल्ये वदतु। साईराजः किं करोति? साईराजः पठति, साईराजः लिखति। अर्णवः अर्णवः किं करोति? अर्णवः योगासनं करोति। अर्णवः किं करोति? अर्णवः खादति। खादति। समर्थः किं करोति? समर्थः पिबति। पुनः एकवारं शुद्धं वदतु। शुद्धं। पुनः पुनः एकवारं शुद्धतया वदतु।
साईराजः किं करोति साईराजः पठति साईराजः लिखति अर्णवः किं करोति अर्णवः योगस्नानं करोति योगासनम योगः आसनम योगः आसनम योगासनम। योगासनं करोति हम्म, अर्णवः किं करोति अर्णवः कदाति समर्थः किं करोति समर्थः पिबति कदाति वदति वदति कदाति किं भवति? अर्णवः कदाति हाँ? अर्णवः किं करोति? अर्णवः खादति खादति खादति। खादति पठति लिखति नास्ति पठति ठ पठति लिखति योगासनं करोति खादति पिबति। वदतु मया सह वदतु वदतु पठति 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 प प प ठ ठ ति ति पठति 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 लिखति लिखति योगासनं करोति योगासनं करोति खादति खादति पिबति। पिबति इदानीं पुनः वदतु पठति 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 फ नास्ति प अस्ति प पठति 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 प प लिप ओनली पश्यतु प प पठति पठति फ न वदतु फ कुतः आनयति एफ नास्ति पी अस्ति पठति पठति लिखति योग योगासनं करोति योगासनं करोति खादति खदति पिबति खा खादति खादति हाँ, पिबति के अच्छे खादति। अस्तु अग्रे अग्रे वदतु दिव्यांशी वदतु अधुना। वरदा किं करोति वरदा गायति वरदा गच्छति वरदा आगच्छति जयश्रीः किं करोति जयश्रीः उत्तिष्ठति जयश्री खादति एतदपि वदतु साईराजः पठति साईराजः लिखति अर्णवः किं करोति अर्णवः योगासनं करोति अर्णवः किं करोति अर्णवः खादति समर्थः किं करोति समर्थः पिबति। संख्यां समीर जी संख्यां वदतु। एकं द्वे त्रीणि चत्वारि चत्वारि बोलिए चत्वारि पञ्च षट् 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 सप्त अष्ट नव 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 दश दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः सप्ततिः अशीतिः नवतिः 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 शतम्। अस्तु अमूल्य वदतु संख्या संख्या एकं
द्वे त्रीणि चत्वारि पञ्च षट् सप्त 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 अष्ट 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 नव दश विंशति विंशति नास्ति, वि के ऊपर अनुस्वारः अस्ति, विंशतिः। विंशतिः त्रिंशत् त्रिंशत् चत्वारिंशत् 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 पञ्चाशत् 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 षष्टिः षष्टिः सप्तिः सप्ततिः सप्ततिः अशीतिः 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 नवतिः शतं शतं शतं। दिव्यांशी संख्या एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतम्। उत्तमम्। जी अमूल्य जी वदतु। चित्रं दृष्ट्वा वदतु संख्याम्। समीर जी भवान् वदतु। एकं त्रीणि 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 चत्वारि उत्तमम्। अमूल्ये नव पञ्च सप्त सप्त काउंट करो तो अष्ट अष्ट अष्टः नहीं अष्ट अष्ट चत्वारि द्वे पञ्च षट् अस्तु अग्रे गच्छामः। इदानीं समयः समयः कः समयः अस्तु सपाद अष्टवादनं पञ्चवादनं सार्धचतुर्वादनं पञ्चवादनं पादोन नववादनं सपाद अष्टवादनं पादोन अष्टवादनम्। इदानीं पश्यामः समयः कः समयः पञ्चवादनं पञ्चवादनं संख्यां पठितवन्तः पञ्चवादनम् इति योजयामः। पञ्चवादनं
अस्तु सपाद अष्टवादनम पादोन अष्टवादनम सार्ध चतुर्वादनम पंचवादनम सपाद पंचवादनम सार्ध पंचवादनम पादोन पंचवादनम एवं चतुर्विधम अस्ति। अस्तु इदानीं पश्यामः पंचवादनम कः समयः पंचवादनम कः समयः षड्वादनम कः समयः सप्तवादनम अष्टवादनम नववादनम दशवादनम एकादशवादनम द्वादशवादनम। अस्तु कः वदति समीर जी वदतु कः समयः पंचवादनम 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 षड्वादनम उत्तमं सप्तवादनम सप्तवादनम दिव्यांशी कः समय अष्टवादनं हम्म, नववादनं दशवादनम् उत्तमम् इदानीम् अमूल्ये भवती वदतु कः समयः एकदशवादनम् एकादशवादनम् एकादशवादनम् एकादशवादनं द्वादशवादनम् द्वादशवादनं द्वादशवादनम् अमूल्ये अत्रापि पठतु कः समयः पञ्चवादनं षट्वादनं षड्वादनं षड्वादनं सप्तवादनं अष्टवादनं उत्तमम् वादनं दशवादनं एकादशवादनं द्वादशवादनम् उत्तमम् अग्रे कः समय इदानीं 15 मिनिट्स् अगेन् सपाद पंचवादनम् कः समयः सपाद पंचवादनम् सपाद षड्वादनम् सपाद सप्तवादनम् सपाद अष्टवादनम् सपाद नववादनम् सपाद दशवादनम् पंचवादनम षड्वादनम सप्तवादनम अष्टवादनम नववादनम समानम केवलं सपाद इति योजयामः सपाद। अस्तु कः समयः समीर महोदय सपाद पंचवादनम सपाद षड्वादनम सपाद सप्तवादनम उत्तमं शिवा दिव्यांशी सपाद एकादशवादनं एकादशवादनम् सपाद एकादशवादनं सपाद अष्टवादनम् उत्तमम् अमूल्ये कः समयः सपाददशवादनं सपाद द्वादशवादनम् द्वादश सपाद द्वादशवादनम् अग्रे अर्धेन सहितं सार्धं पादेन सहितं सपादं पादेन सहितं सपाद अर्धेन सहितं सार्धम् अर्धः समयः भवति अर्धघण्टा अग्रे गच्छामः तदा किं भवति सार्ध पंचवादनं सार्ध षड्वादनं सार्ध सप्तवादनं सार्ध अष्टवादनं सार्ध नववादनं सार्ध दशवादनं सार्ध एकादशवादनं सार्ध द्वादशवादनम्। शिवांशी दिव्यांशी प्रियांशी सर्वे वदन्तु सार्धपञ्चवादनं सार्धषड्वादनं सार्धसप्तवादनं
उत्तमम्। इदानीं समीर्जी भवान् वदतु। सार्ध एकादशवादनम्। सार्ध एकादशवादनं। सार्ध एकादशवादनं। सार्ध एकादशवादनम्। सार्ध अष्टवादनम्। सार्ध नववादनम्। सार्ध दशवादनम्। उत्तमम्। अमूल्ये अमूल्ये भवती अपि वदतु। आरम्भत वदतु। भवत्या ध्वनि मन्दायते, किञ्चित् उच्चैः वदतु। सार्ध पञ्चवादनं, सार्ध षड्वादनं, सार्ध सप्तवादनं, सार्ध एकदशवादनं, इतः अत्र अस्ति सार्ध सप्त के बाद सार्ध अष्ट। सार्ध अष्टवादनं, सार्ध नववादनं, सार्ध दशवादनं, सार्ध एकदशवादनं, एक नास्ति, एका अ आ क का एका। एकादशवादनं, सार्ध द्वादशवादनं, द्वा द्वादशवादनं, द्वादशवादनम्। अस्तु, इदानीं पादोन। पाद ऊन। ऊन अर्थात् न्यून। न्यून न्यूनम्। तर्हि पादोन। एकः पादः न्यूनः अस्ति, अतः ऊनः अस्ति। ऊनः न्यूनः इत्यर्थः। पादोन षड्वादनं, पादोन सप्तवादनं, पादोन अष्टवादनं, पादोन नववादनं, पादोन दशवादनं, पादोन एकादशवादनं, पादोन द्वादशवादनं, पादोन एकवादनं। कः वदति, कः समयः? पादोन षड्वादनं, पादोन सप्तवादनं, पादोन अष्टवादनं, पादोन नववादनं, पादोन दशवादनं, पादोन एकदशवादनं, पादोन द्वादशवादनं, एकवदनं। कमालं कृतवती भवती। अस्तु, धन्यवादः। हाँ, समीर जी पठतु। पादोन षड्वादनम्, पादोन सप्तवादनम्, पादोन अष्टवादनम्, पादोन नववादनम्, पादोन दशवादनम्, पादोन एकादशवादनम्, एकादश। पादोन एकादशवादनम्, पादोन द्वादशवादनम्, पादोन एकवादनम्, अग्रे वदतु। पादोन द्विवादनम्। पादोन द्विवादनम्, पादोन द्विवादनम्, पादोन त्रिवादनम्, त्रिवादनम्, पादोन चतुर्वादनम्, पादोन चतुर्वादनम्, पादोन पञ्चवादनम्, पादोन षड्वादनम्। दिव्यांश। पादोन षड्वादनं, पादोन सप्तवादनं, पादोन अष्टवादनं, पादोन नववादनं, पादोन दशवादनं, पादोन एकादशवादनं, पादोन द्वादशवादनं, पादोन एकवादनं। अग्रे। पादोन द्विवादनं, पादोन त्रिवादनं, पादोन चतुर्वादनं, पादोन पञ्चवादनं। पादोन चतुर्वादनम्। अस्तु, वयं यदा किमपि में शान्तिमन्त्रम् अपि वदामः। अस्तु,
तो शांति मंत्रम एवं भवति सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखम् आप्नुयात् अथवा दुःखभाग् भवेत् इत्यपि पाठः अस्ति। अस्तु, दुःखम् आप्नुयात्, दुःखम् आप्नुयात् अथवा दुःखभाग् भवेत् इति। कः अर्थः? सर्वे सुखिनः भवन्तु, सर्वे सुखिनः भवन्तु, सर्वे ऑल इत्यर्थः, सर्वे सर्वे केवलं मनुष्याः, सर्वे प्राणिनः। अस्माकं भारतीय संस्कृति बहु पुरातनी संस्कृति अस्ति, चिरपुरातनी संस्कृति, नित्य नूतना संस्कृति अस्ति, प्राचीना अस्ति, सनातनी अस्ति, आधुनिकी अपि अस्ति। नित्यं प्रतिदिनं एव्रीडे प्रतिदिनं नित्यं नवीना अस्ति, नूतना अस्ति। तो किम् अस्ति? एतादृशी प्रार्थना अस्माकं भारतीय परम्परायाम् अस्ति। वयं भारतीयाः, वयं सर्वेषां प्राणिनां कृते प्रार्थनां कुर्मः। प्रतिदिनं प्रातः काले सायंकाले ईश्वरस्य आराधनां कुर्मः, ईश्वरस्य ध्यानं कुर्मः, भगवतः वन्दनां कुर्मः। आदिनं एषा भारतभूमिः कर्मभूमिः अस्ति, योगभूमिः अस्ति। तर्हि आदिनं वयं कर्म कुर्मः, श्रेष्ठ श्रेष्ठ कर्माणि कुर्मः, उत्तमोत्तमानि कर्माणि कुर्मः। सर्वोत्तमं कर्म, कर्म अर्थात कार्यं। परन्तु अस्माकं मनसि कीदृशः भावः भवति? केवलम् अहं सुखी भवेयम् इति न भवति। भारतस्य संस्कृति एवं न बोधयति, एवं न शिक्षयति यत् केवलम् अहं सुखी भवेयम् एवं न प्रार्थयति भगवन्तः। केवलं भारतम् एव सुखी भवेत् इति अपि अस्माकं पद्धतिः परंपरा नास्ति। वयं संपूर्णस्य विश्वस्य प्राणिनां विषये, मानवानां कल्याणस्य विषये चिन्तनं कुर्मः, प्रार्थनां कुर्मः। अतः वयं किं वदामः? सर्वे भवन्तु सुखिनः, सर्वे सुखिनः भवन्तु, सर्वे सुखस्य अनुभवं कुर्वन्तु, सर्वे प्रसन्नाः भवन्तु, सुखिनः भवन्तु इति। कोऽपि दुःखी न भवेत् इति अर्थः। पुनः सर्वे सन्तु निरामयाः, सर्वे निरामयाः सन्तु अर्थात सर्वे स्वस्थाः सन्तु, आरोग्यमयाः सन्तु, सर्वेषाम् आरोग्यं भवतु, कस्यापि अनारोग्यं न भवतु, कस्यापि दुःखं कष्टं मा भवतु। पाश्चात्य संस्कृति वदति अहमेव केवलं सुखी भवे, व्यक्ति केन्द्रितं चिन्तनं न भवति, सर्व केन्द्रितं चिन्तनं भवति, विश्व केन्द्रितं, समाज केन्द्रितं, राष्ट्र केन्द्रितं चिन्तनम् अस्ति अस्माकं। व्यक्तिः प्रधानः नास्ति अत्र, अत्र राष्ट्रं प्रधानं, देशः प्रधानं, विश्वं प्रधानम्। अतः सर्वे निरामयाः सन्तु, सर्वे स्वस्थाः सन्तु, सर्वे भद्राणि पश्यन्तु, सर्वे पश्यन्तु। किं पश्यन्तु? भद्राणि पश्यन्तु। कानि पश्यन्तु? भद्राणि, भद्रं भद्रे भद्राणि, अर्थात भद्रम अर्थात कल्याणम,
सर्वे मंगलम पश्यन्तु, कल्याण मार्गान पश्यन्तु, भद्र मार्गान, कल्याण मार्गान, अभ्युदय मार्गान पश्यन्तु। यत्र सर्वेषां मंगलम भवतु तादृशं मंगलम सर्वे पश्यन्तु। पुनः मा अर्थात न, कश्चित् कोई भी, कश्चित् अर्थात एकः जनः अपि दुःखं मा आप्नुयात्, दुःखं न प्राप्नुयात् इति। कोऽपि दुःखं न प्राप्नुयात् अर्थात सर्वे सुखं प्राप्नुयुः, सुखम एव सर्वे प्राप्नुयुः। मां कश्चित् दुःख भाग भवेत्, कोऽपि दुःख भागी, दुःख भाग अर्थात दुखी मा भवेत्, सर्वे सुखिनः भवन्तु। अतः वयम् एतादृशीं प्रार्थनां कुर्मः। शान्ति मंत्र रूपेण अपि वयं वदामः। शान्ति मंत्रः सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात्, मा कश्चित् दुःखभाग् भवेत्। एवम् अस्तु, समीर जी पठतु एतादृशीम् उत्तमां श्रेष्ठां प्रार्थनां पठतु भवान्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत्। मा कश्चित्, पुनः पठामि। मा कश्चित् मा कश्चित् दुःखभाग् भवेत्, दुःखभाग् भवेत्। अस्तु, दिव्यांशी पठतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। उत्तमम्। अमूल्य। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखमाप्नुयात् दुःखमाप्नुयात् अथवा दुःखभाग् भवेत्। एवम् अपि पंक्तिः अस्ति, पाठभेदः अपि। अस्तु, धन्यवादः। थैंक यू इति वदामः तर्हि धन्यवादः। पुनर्मिलामः इति वदामः, पुनर्मिलामः। एवं धन्यवादः, वेलकम, स्वागतम् इति वदामः। वेलकम कृते किं वदामः? स्वागतम्, स्वागतम्, स्वागतम्। हाँ, पुनः एक बार हम सर्वे वीडियो उद्घाटयामः वा? पश्यन्तु कथं सुन्दरं लगति। एक बार हम वीडियो उद्घाटयन्तु। वाह, समीर जी। इदानीम् अमूल्या अपि उद्घाटयतु, दिव्यांशी अपि उद्घाटयतु। अमूल्या उद्घाटयति, उद्घाटयति। किं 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 वदति? अस्तु, चिंता नास्ति। हाँ, सुप्रभातम् इति वदामः वयं। प्रातः काले गुड मॉर्निंग इति अभ्यासः अभवत् भारते। तर्हि गुड मॉर्निंग इत्यस्य कोऽपि बहु विशिष्टः अर्थः न भवति, अतः सुप्रभातम् इति वदामः। वेलकम, स्वागतम, सुस्वागतम, थैंक यू, धन्यवादः। पुनः गुड आफ्टरनून इति वदामः। तो शुभ मध्याह्नम्, शुभ मध्याह्नम्। पुनः गुड इवनिंग, शुभ संध्या।
अस्तु नहीं, गुड इवनिंग, शुभ अपराह्नम, किं किं भवति? गुड मॉर्निंग भवति, अनन्तरं किं भवति भो? गुड आफ्टरनून, पुनः शुभ मध्याह्नं गुड इवनिंग, शुभ संध्या, शुभ संध्या पुनः गुड नाइट, शुभ रात्रिः। शुभरात्रिः वदतु पुनः, सुप्रभातम, सुप्रभातं शुभ मध्याह्नं, शुभ मध्याह्नं शुभ संध्या, शुभ संध्या शुभ रात्रिः। शुभरात्रिः नमो नमः, नमो नमो नमः, नमो नमः नमस्ते, नमस्ते नमस्कारः, नमस्कारः, नमस्कारः नमस्कारः। पुनः वदन्ति सॉरी सॉरी वदन्ति सॉरी, तो किं? क्षम्यताम्, क्षम्यतां क्षम्यताम्। क्षम्यतां हेलो हेलो वदन्ति हरि ओम्, हरि ओम् हरि ओम्। तो एकं गीतं गायामः, अस्तु? गीतं दिव्यांशी अपि गायतु, अमूल्या अपि, समीर अपि, त्रयः मिलित्वा गायन्तु, अस्तु? हेलो हेलो मास्तु, हेलो हेलो मास्तु, मास्तु मतलब मा अस्तु, हेलो हेलो मास्तु, हरि ओम वदतु, हरि ओम वदतु, हेलो हेलो मास्तु, हेलो हेलो मास्तु, हरि ओम वदतु, हरि ओम वदतु, गुड मॉर्निंग मास्तु, गुड मॉर्निंग मास्तु, सुप्रभातं वदतु, सुप्रभातं वदतु, गुड आफ्टरनून किं भवति? अनन्तरं किं भवति? शुभ मध्याह्नम्, इंग्लिश में किं वदन्ति? गुड आफ्टरनून, तो गुड आफ्टरनून मास्तु, गुड आफ्टरनून मास्तु, शुभ मध्याह्नं वदतु, शुभ मध्याह्नं वदतु, गुड इवनिंग मास्तु, गुड इवनिंग मास्तु, शुभ शुभ संध्या, वदतु, शुभ संध्या वदतु, गुड नाइट मास्तु, गुड नाइट मास्तु, शुभ रात्रि वदतु, शुभ रात्रि वदतु, वेलकम मास्तु, वेलकम मास्तु, सुस्वागतं वदतु, सुस्वागतं वदतु, ओके ओके मास्तु, ओके ओके नास्तु, मास्तु मास्तु, ओके ओके मास्तु, ओके ओके मास्तु, अस्तु अस्तु वदतु, अस्तु अस्तु वदतु, वेलकम वेलकम मास्तु, वेलकम वेलकम मास्तु, सुस्वागतं वदतु, सुस्वागतं वदतु, थैंक यू मास्तु, थैंक यू मास्तु, धन्यवादः वदतु। धन्यवादः वदतु। उत्तमं। दिव्यांशी वदतु एतत् गीतम्। डैडी मम्मी मास्तु, डैडी मम्मी मास्तु, जनकः जनकः जननी वदतु, जनकः जननी वदतु, डैडी मम्मी मास्तु, डैडी मम्मी मास्तु, माता पिता वदतु, माता पिता वदतु, माता पिता वदतु, माता पिता वदतु, ब्रदर सिस्टर मास्तु, ब्रदर सिस्टर मास्तु, भ्राता भगिनी वदतु, भ्राता भगिनी वदतु, गुड मॉर्निंग मास्तु, गुड मॉर्निंग मास्तु, किं वदतु, सुप्रभातं वदतु,
हेलो हेलो मास्तु। किं वदतु? हरि ओम वदतु। उत्तमम्। हाँ, अमूल्या जी, किं किं मास्तु, किं किं वदतु? हेलो हेलो मास्तु। हम्म। हरि ओम वदतु। अस्तु। हाँ गुरुजी। सर सर मास्तु। गुरुजी वदतु। अस्तु तर्हि सम्यक् अस्ति। समीर जी, किं किम् अस्तु, किं किं मास्तु? हेलो हेलो मास्तु हरि ओम वदतु गुड मॉर्निंग मास्तु सुप्रभातं वदतु गुड आफ्टरनून मास्तु शुभ मध्याह्नं वदतु गुड इवनिंग मास्तु शुभ मध्याह्नं वदतु गुड नाइट मास्तु शुभ रात्रि वदतु हेलो हेलो मास्तु हरि ओम वदतु। उत्तमम्। दिव्यांशी वदतु, सम्पूर्णं वदतु। गुड मॉर्निंग मास्तु। सुप्रभातं वदतु। गुड आफ्टरनून मास्तु। शुभ मध्याह्नं वदतु। गुड इवनिंग मास्तु। शुभ संध्या वदतु। गुड नाइट मास्तु। शुभ रात्रि वदतु। हेलो हेलो मास्तु। हरि ओम वदतु। मम्मी डैडी मास्तु। जनकः जननी वदतु। अथवा माता पिता वदतु। पुनः वदतु। जनकः जननी स्थाने माता पिता अपि वक्तुं शक्यते। जनकः जननी मास्तु। माता पिता। जनकः जननी मास्तु। सॉरी अरे सॉरी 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 मास्तु, सॉरी सॉरी मास्तु, सॉरी क्षम्यतां सॉरी मास्तु क्षम्यतां वदतु। क्षम्यतां वदतु। सॉरी सॉरी मास्तु। अमूल्ये, सॉरी सॉरी मास्तु, क्षम्यतां वदतु। क्षम्यतां वदतु। प्लीज प्लीज मास्तु, कृपया वदतु, कृपया। प्लीज प्लीज मास्तु कृपया। वदतु। अस्तु तर्हि शोभनम्। अमूल्या जी, भवती अपि वदतु अग्रे। हेलो हेलो मास्तु। हम्म, गुड मॉर्निंग। न न न, हेलो हेलो मास्तु हरि ओम वदतु। हरि ओम वदतु। अग्रे। फॉरगॉट, आई फॉरगॉट गुरुजी। दिव्यांशी अस्ति मैडम जी। अहं सर् नास्मि। दिव्यांशी वदतु। मैडम मैडम मास्तु, महोदया वदतु। सर् सर् मास्तु, आचार्यः वदतु। दिव्यांशी पाठयतु। चलो दिव्यांशी वदति, भवती रिपीट करोतु। अस्तु गुरुजी। हेलो हेलो मास्तु। हेलो हेलो मास्तु। हरि ओम वदतु। हरि ओम वदतु। गुड मॉर्निंग मास्तु। गुड मॉर्निंग मास्तु। सुप्रभातं वदतु। सुप्रभातं वदतु। गुड आफ्टरनून मास्तु। गुड आफ्टरनून मास्तु। शुभ मध्याह्नं वदतु। शुभ मध्याह्नं वदतु। गुड इवनिंग मास्तु। गुड इवनिंग मास्तु। शुभ संध्या वदतु। शुभ संध्या वदतु। गुड नाइट मास्तु। गुड नाइट मास्तु। शुभ रात्रि वदतु। शुभ रात्रि वदतु।
मम्मी डैडी मास्तु मम्मी डैडी मास्तु जनकः जननी वदतु जनका जननी वदतु मम्मी डैडी मास्तु मम्मी डैडी मास्तु माता पिता वदतु माता पिता वदतु सॉरी सॉरी मास्तु सॉरी मास्तु क्षम्यतां वदतु क्षम्यतां वदतु प्लीज प्लीज मास्तु प्लीज मास्तु कृपया है कृपया अस्ति कृपया वदतु कृपया वदतु डोंट वेरी मास्तु डोंट वेरी मास्तु चिंता मास्तु वदतु चिंता मास्तु चिन्ता मात् वदतु अस्तु तर्हि सम्यक् अस्ति अभ्यासं कुर्मः पुनः श्वः मिलामः कः समयः 8:00 अस्तु श्वः मिलामः कदा मिलामः 7:00 मिलामः अस्तु इतोपि एकं संख्यागीतं वदामः संख्यागीतं वयं संख्यां पठितवन्तः खलु संख्यां तो संख्यागीतम् अस्तु दिव्यांशी भवती अपि वदतु समीर जी मया सह मिलित्वा वदन्तु एकवारं सर्वेषां ध्वनि आगच्छति वा अत्र जी ओम वदन्तु ओम ओम किञ्चित् मध्ये मध्ये तत्र ब्रेक भवति ब्रेक इत्युक्ते विरामः भवति पश्यामः परन्तु एकं द्वे एकं द्वे वदन्तु सर्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे त्रीणि चत्वारि आनय वारि त्रीणि चत्वारि आनय वारि त्रीणि चत्वारि आनय वारि चत्वारि आनयवारि पञ्च षट् कराभ्यां फट् पञ्चाशत् कराभ्यां फट् फट् सप्त अष्ट संस्कृतनिष्ठ सप्त अष्ट संस्कृतनिष्ठा सप्त अष्ट संस्कृतनिष्ठ अष्ट संस्कृतनिष्ठा नव दश संस्कृतं वद नवदश संस्कृतं वद एकं द्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे अहम् एकवारं वदामि भवन्तः द्विवारं वदन्ति अस्तु एकं द्वे वदन्तु सर्वे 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 त्रीणि चत्वारि आनय वारि चत्वारि आनय वारि त्रीणि चत्वारि आनय वारि चत्वारि आनय वारि पञ्च षट् कराभ्यां फट् पञ्चाशत् कराभ्यां फट् पञ्च षट् कराभ्यां फट्
करः कराभ्याम करेण कराभ्याम कराभ्याम फट कराभ्याम कराभ्याम हस्ताभ्याम फट सप्त अष्ट संस्कृतनिष्ठ सप्त अष्ट अष्ट संस्कृतं संस्कृतं निष्ठ संस्कृतनिष्ठ सप्त सप्त अष्ट संस्कृतनिष्ठ सप्त सप्त अष्ट अष्ट संस्कृतं संस्कृतनिष्ठ निष्ठ नवदश सप्त संस्कृतं वद नवदश नवदश संस्कृतं संस्कृतं वद वद नवदश संस्कृतं संस्कृतं वद वद नवदश संस्कृतं पठ संस्कृतं वद किमपि भवितुमर्हति अस्तु कः वदति गीतं कः स्मरणं कृतवती संख्या समीर जी वदतु संख्या गीतम् एकं द्वे याद नहीं हुआ महोदय क्षमा कीजिए क्षम्यता क्षम्यतां। दिव्यांशी एकं द्वे वदन्तु सर्वे अग्रे त्रीणि चत्वारि त्रीणि चत्वारि आनय वारी वारी अर्थात जलम आनय जलम आनय हरि ओम जलम आनय वारी अग्रे त्रीणि चत्वारि आनय वारि पञ्चाशत् कराभ्यां फट् सप्त अष्ट संस्कृतनिष्ठ संस्कृतनिष्ठ नवदश दश संस्कृतं संस्कृतं वद पठ वद वद अस्तु अमूल्या जी स्मरणे अस्ति गीतम् प्रैक्टिस करो अभ्यासं करो एकं द्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे हम्म, त्रीणि चत्वारि आनय आनय आनयवानि पञ्च षट् पञ्चषट् कराभ्यां हस्ता कराभ्यां फट् कराभ्यां पट् पञ्चाशत् कराभ्यां पट् कराभ्यां पठन फट् एफ पी नास्ति पट् सप्त अष्ट सप्त अष्ट अष्ट संस्कृत सप्त अष्ट अष्ट संस्कृत पठ संस्कृतनिष्ठ सप्त निष्ठः अष्ट संस्कृतनिष्ठ सप्त अष्ट संस्कृतः विसर्गः नास्ति सप्त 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 अष्ट संस्कृतनिष्ठ सप्त अष्ट संस्कृतनिष्ठः निष्ठः ट ठ नवदश नवदश संस्कृतं वद संस्कृतं वद एकवारम् अभ्यासं कारयति दिव्यांशी भवती अभ्यासं कारयतु अमूल्यायाः एकं द्वे वदन्तु सर्वे एकं द्वे वदन्तु सर्वे त्रीणि चत्वारि आनय वारि त्रीणि चत्वारि आनयवानि पञ्चषट् कराभ्यां फट्
पंचाशत् पञ्चाशत् कराभ्यां फट् पञ्चाशत् कराभ्यां फट् सप्त अष्ट संस्कृतनिष्ठा सप्त अष्ट संस्कृत निष्ठा निष्ठा नवदश संस्कृतं नवादश वद नवादश नवदश संस्कृतं वद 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 नवदश संस्कृत वध कृतं वद संस्कृत अस्तु समीर जी वदतु एकम् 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 एकं वदतु एकम् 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 एकमेकम् एकम् एकम् एकमिति वदतु एकमिति वदतु एकमेकम् एकम् एकम् एकमिति वदामः एकमेकम् एकम् एकम् एकमिति वदामः द्वे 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 इति वदामः द्वे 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 इति वदामः त्रीणि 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 इति वदामः त्रीणि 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 इति वदामः त्रीणि इति वदामः त्रीणि इति वदामः चत्वारि चत्वारि इति वदामः चत्वारि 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 इति वदामः पञ्च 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 इति वदामः पञ्च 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 इति वदामः षट् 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 इति वदामः षट् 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 इति वदामः सप्त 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 इति वदामः सप्त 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 इति वदामः अष्ट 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 इति वदामः अष्ट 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 इति वदामः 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 नव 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 इति वदामः दश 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 इति वदामः दश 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 इति वदामः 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 एकमेकम् एकम् एकम् एकमिति वदामः एकमेकम् एकम् एकम् एक इति वदामः द्वे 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 इति वदामः द्वे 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 इति वदामः त्रीणि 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 इति वदामः त्रीणि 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 इति वदामः चत्वारि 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 इति वदामः चत्वारि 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 इति वदामः पञ्च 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 इति वदामः पञ्च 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 इति वदामः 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 षट् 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 इति वदामः षट् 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 इति वदामः सप्त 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 इति वदामः सप्त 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 इति वदामः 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 अष्ट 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 इति वदामः अष्ट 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 इति वदामः नव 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 इति वदामः नव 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 इति वदामः नव इति वदामः नव इति वदामः दश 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 इति वदामः दश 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 इति वदामः उत्तमं दिव्यांशी वदति अमूल्या गायति पुनः अमूल्या अभ्यासं करोति दिव्यांशी अभ्यासं कारयति एका कारयति एका करोति वदन्तु एकम् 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 इति वदामः एकम् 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 इति वदामः
द्वे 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 इति वदामः। द्वे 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 इति वदामः। त्रीणि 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 इति वदामः। त्रीणि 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 इति वदामः। चत्वारि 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 इति वदामः। चत्वारि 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 इति वदामः। पञ्च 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 इति वदामः। पञ्च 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 इति वदामः। षट् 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 इति वदामः। षट् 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 इति वदामः। सप्त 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 इति वदामः। सप्त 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 इति वदामः। अष्ट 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 इति वदामः। अष्ट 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 इति वदामः। नव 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 इति वदामः। नव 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 इति वदामः। दश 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 इति वदामः। दश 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 इति उत्तमम्, शोभनम् अस्ति। तो वयम् अग्रे अभ्यासं करिष्यामः। अस्तु, श्वः मिलामः। अभ्यासं कृत्वा आगच्छामः। संख्या गीतं गीतद्वयमपि स्मृत्वा आगच्छामः। समयम् अपि पठित्वा आगच्छामः। अस्तु अस्तु, शुभरात्रिः। नमो नमः, धन्यवादः।